नमस्ते प्रिय प्रेक्षकाः समृद्धिवार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। अमेरिका इरान् युद्धपश्चात्तले स्थलयुद्धे स्वसैन्यान् प्रेषयितुं सज्जीकृत्य अमेरिका इस्रायेल् राष्ट्रे स्थलयुद्धार्थं च 57,000 सैनिकाः सन्नद्धाः भवन्तीति अमेरिका राष्ट्र अधिकृताः। 3+ वर्षात् परम् अमेरिका राष्ट्रेण कृतः बृहत् सैनिकविन्यासः एव इरान् राष्ट्रे सम्भवति। सैनिकान् अभिभाव्य 50-300 विमानैः 300 युद्धविमानैः साकं USS ट्रिपोळि इति महायुद्धनौका च सन्निहितः अस्ति। इरान् राष्ट्रस्य कार्ग् द्वीपसमूहं लक्ष्यीकृत्य एव तेषां सञ्चारः इति ज्ञायते। आगामिनिषु दिनेषु 10,000 सैनिकानपि प्रेषयितुम् अमेरिका राष्ट्र पेण्टगन् पद्धतिः आविष्करोति च। इरान् राष्ट्र अधीने वर्तमानस्य सम्पुष्टीकृत युरेनियं निगृहीतुम् उत प्रधान क्रूड् ऑयिल् तैल उत्पादनकेन्द्रस्य कार्ग् द्वीपसमूहस्य नियन्त्रणं च अमेरिका इस्रायेल् राष्ट्रयोः पद्धतिः। ഖത്തർ രാഷ്ട്രस्य അൽ ഉദൈദ്, UAE രാഷ്ട്രस्य അൽ ദാഫ്ര പ്രഭൃതി വ്യോമപത്തനസ്ഥാനെ ബഹ്റൈൻ രാഷ്ട്രस्य പഞ്ചമനൗകസേന च युद्धसज्जीकरणे सक्रियरूपेण वर्तते। मुम्बै नगरस्य नवी मुम्बै द्वितीयविमानपत्तनस्थानात् एप्रिल् मासात् अधिकयात्राविमानसङ्घानि आरब्धुं विमानपत्तनसङ्घः निश्चिताय। 22 प्रतिदिन सेवनात् 8 यात्रा सेवनेषु प्रवेष्टुमेव पद्धतिः। आहत्य प्रतिवारं 92+1,000 यात्रासेवनानि भवेयुः। केरळराज्यं प्रति कण्णूर् अनन्तपुरी देशयोः 2 सेवने भवितारौ। 37 नूतन विमानसेवनानि एव आरभन्ते। अधुना दिल्ली, बेङ्गलूर्, लक्नौ, कोच्चिन्, वाराणसी प्रभृतिषु विमानपत्तनस्थानेषु सेवनानि सन्ति। आकाश एयर, इंडिगो, एयर इंडिया संघाः एव यात्रासेवनानि निर्वहन्ति। धन्यवादः।